పంపిస్తాను. मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरशनाय नमः अच्युताय नमः जनार्दनाय नमः हरे नमः श्रीकृष्णाय नमः ओम श्री वेंकटेशाय नमः श्रीनिवासाय नमः लक्ष्मीपते नमः मनामि अमृतां सवे नमः जगद्वन्द्याय नमः गोविन्दाय नमः शाश्वताय नमः प्रभवे नमः शेषाचलयाय नमः देवाय नमः केशवाय नमः मधुसूदनाय नमः अमृताय नमः धन्याय नमः हिरण्याय नमः लक्ष्म्याय नमः नित्यपुष्टाय नमः विवावच्चाय नमः आदित्याय नमः दीप्त्याय नमः दीप्ताय नमः वसुधारिण्ये नमः कमलाय नमः कान्ताय नमः कामाक्षये नमः लोकशोकविनाशन्ये नमः धर्मलयाय नमः करुणाय नमः लोकमाध्ववाय नमः पद्ममुखे पद्मनाभप्रियाय नमः रमाय शुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकङ्कटाग्रशृङ्गाग्रमङ्गला नीलाचलनिवासः नित्याय परमात्मने सुभद्राप्रान्नाथाय श्रीजगन्नाथ मङ्गलम् वेदवेदाङ्गवेदध्याय मेघश्यामलमूर्ते पुंसामोहनरूपाय पुण्यसम्यामन्दवासरे पूर्वाभाद्रनक्षत्रजाताय श्री आंजनेयाय मंगलम श्रवणानक्षत्रजाताय श्री वेणुगोपालनिवासाय नित्याय परमात्मने अथ श्रेषोक्तम् ओम हिरण्यवर्णां हरणें सुवर्णरचितस्तमावः तामाह जातवेदो लक्ष्मी मनपगामिने शान्तोस्थिता हिरण्यप्रेकहर आमध्यां जलन्ते तृप्तां तर्पयन्ते अग्नेस्थिताम् अग्नवर्णां तामिहोपभे श्रियं मनसवासमशीमहे सुप्रीतो सुप्रसन्न वरतो भवत तदा स्थानं यदा सुखं समर्पयामि मनोवाञ्छा फलसिद्धिरस्तु प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये ओम विश्वक्सेनं सकलविघ्नगजानन पद्मार्गं गजाननमहर्निश देवं निर्मल श्री महाविष्णुराज्ञेय प्रवर्तमान सत्य ब्रह्मणः द्वितीयपरार्धे श्वेतवरागल्पे वैवस्वतवनवन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे उत्तरायणा मध्ये श्री क्रोधिनाम संवत्सरे योगे शुभकरण शुभमुहूर्त भानुवासरे शुभयोगे शुभकरण शुभमुहूर्त एवं गणविशेषण विशिष्टायां शुभदिनौ अस्य देवदेवस्य श्री विघ्नेश देवताभ्यो नमः। श्री विघ्नेश देवपत्ने मालती नामधेयस्य अस्य पुत्रः नामधेयस्य अस्य पुत्रिः श्रीनिका नामधेयस्य सकुटुम्बस्य सपुत्रकस्य सबान्धवस्य सपरिवारयोऽवश्यवतमो रस तस्य भाजयदेनः उचितीर्विमातरः तस्मारङ्गमाहमव यस्य अक्षयाय जन्मद आपो जनयदाचिनः जागुं प्रियो अस्तवायुत्तरगुं तदस्तं चक्रमाणस्त्रेभो
విష్ణు వస్తు తవసస్తవియాంతేషగుష్యనామ ఓం దక్షిణ్యోరాగు జై శ్రీమద్రమణ గోవింద ఏడుకొండవాడ వెంకటరమణ గోవింద గోవింద గోదాదేవికే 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 పూజితం మయా దేవా పరిపూర్ణం తదస్మేన ధ్యానాభావనాది షోడశోపచార పూజయాచ నైవేద్యాచ శ్రీ మహాలక్ష్మీ దేవతాభ్యో నమః సుప్రీత సుప్రసన్న పురుష శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతే ధనం ధాన్యం పశుం బహుపుత్రలాభం శత సంవత్సరం దీర్ఘమాయు మనోవాంఛ. మంగళం నీలాజల్నివ